Jai Shri Krishna. This video is for Gita Olympia 2025 and today I am going to recite Srimad Bhagavad Gita Adhyay 8 Akshar Brahma Yog. Vasudeva Sutan Devam Kamsa Chanuramardanam Devaki Paramanandam Krishnam Vande Jagadgurum Krishnam Vande Jagadgurum Om Shri Paramatmane Namaha Srimad Bhagavad Gita Atha Ashtamodhyayah Arjuna Uvacha किं तद्ब्रह्म किमध्यात्मं किमं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कुत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावो भवकरो विसर्गः कर्मसंज्ञितः अधिभूताक्षरो भावः पुरुषादितदैवतम् अधियज्ञहमेवात्र देहभृतं वरः अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः पश्याति न समद्भावन् याति नास्तस्य संशयः यं यं वापि स्मरन् भावन् त्यज्यन्ति कलेवरम् तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मयि अर्पितमनो बुद्धिर्मामेवैष्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परं पुरुषं दिव्यं याति पार्थानुचिन्तयान् कविं पुराणमनुशासितारम् अनोरणीयां समुदस्तम् सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णन्तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यन् यदक्षरं वेदवितो वदन्ति विशन्ति यद्यत्तयो वितरागा यदिच्छन्तो ब्रह्मचर्यचरन्ति तत्ते पदं सत्सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोवृत्ति निरुध्य च वृद्धार्यात्मनः प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मानमस्मरन् यः प्रयाति त्यजन् देहं स याति परां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यशः तस्याहं सुबलः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परां गताः आब्रह्मभुवनाल्लोकाः पुनरावृत्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयोगपर्यप्तन्त अहर्ब्रह्म न विदुः रात्रियुगसहस्राणां ते होरात्रविदो जनाः अव्यक्तादव्यक्तः सर्वा प्रभवन्त्यः हरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाप्यक्तसंज्ञके भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमवेश्यः पार्थ प्रभवत्यः हरागमे परस्मास्तु भवोऽन्यो व्यक्तो व्यक्तान्त सनातनः यस्य सर्वेषु भूतेषु नस्त्यशु न विशञ्चति अव्यक्तोऽक्षर इत्युक्तः समाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धामं परमं मम पुरुषस्य परः पार्थ भक्त्या लभय संज्ञया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वावृतम् आवृतं चैव योगिनः प्रयातयान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरशुक्लः षण्मासा उत्तरायणं तत्र प्रयात
गच्छन्ति ब्रह्म ब्रह्मविदो जनाः। धूमरात्रिस्तथा कृष्णश्चनमासा दक्षिणायनं यत् तत्र चन्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते। शुक्लकृष्णे गति ज्योते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अनन्या वर्तते पुनः नैते स्मृति पार्थ जानन् योगी मय्याति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन। वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानुपैति चाद्यम्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्यायः। योगेशं सच्चिदानन्दं वासुदेवं भजप्रियं धर्म संस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं जय श्री कृष्णा। धन्यवाद।